नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 27तमः श्लोकः अहमत्र पठामि। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। अतः श्लोकस्य पदच्छेदः प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ता अहम् इति मन्यते। अतः श्लोकस्य अन्वयः प्रकृतेः गुणैः सर्वशः कर्माणि क्रियमाणानि अहङ्कारविमूढात्मा अहं कर्ता इति मन्यते। अतः श्लोकस्य सारांशश्च सत्वरजस्तमोयुक्तैः प्रकृतेः गुणैः एव सर्वकर्माणि क्रियमाणानि सन्ति। अहङ्कारी अविवेकी च नरः अहमेव कर्ता अहमेव करोमीति विचारयति च। धन्यवादः।